हरि ओं शुक्रकवचं ध्यानं मृळालकुन्देन्दुपयोजसुप्रभं पीताम्बरप्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महन्तं ध्यायेत्कविवाञ्छितमर्धसिद्धये अधशुक्रकवचम्। शिरो मे भार्गवः पातु बालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रुत्वो मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोसनः पातु कण्ठं श्रीकण्ठः भक्तिमान् भुजो तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः नाभिं भृगुसुतः पातु मज्जं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाड्याहरः पातु जङ्गे ज्ञानवताम्बरः गुल्भौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः या इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडां भार्गवस्य प्रसादतः। इति श्रीब्रह्माण्डपुराणे शुक्रकवचं सम्पूर्णम्।